इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। प्रधानमंत्री नरेन्द्र मोदी श्वः नवदिल्लीस्थे प्रगति मैदान क्षेत्रे वर्ल्ड फूड इंडिया इति प्रदर्शनीम् उद्घाटयिष्यति। भारतेन 27 अन्यदेशैः यूरोपीय संघेन च सह ब्रिटेन देशे संजाते एकस्मिन् उपवेशने विश्वस्य सर्वप्रथमम् आर्टिफिशियल इंटेलिजेंस सुरक्षा इति सन्धिपत्रं हस्ताक्षरितम्। भूटानस्य नरेशः जिग्मे खेसर नामग्याल वांगचुक 8 दिवसानाम् आधिकारिक यात्रायै श्वः भारतम् आगमिष्यति। राष्ट्रीय क्रीडासु महाराष्ट्रेण 58 स्वर्णपदकैः सह 42,100 पदकानि विजित्य पदक तालिकायां स्वकीय वर्चस्वं यथावत् धृतमस्ति। अपि च ICC इति क्रिकेट विश्व चषक क्रीडाद्वन्द्वे मुम्बय्याः वानखेड़े स्टेडियम इति क्रीडाङ्गणे भारत श्रीलङ्कयोः मध्ये क्रीडास्पर्धा प्रचलति। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी श्वः नवदिल्लीस्थे प्रगति मैदान क्षेत्रे वर्ल्ड फूड इंडिया इति प्रदर्शनीम् उद्घाटयिष्यति। अस्य 3 दिवसात्मकस्य कार्यक्रमस्य आयोजनं खाद्य प्रसंस्करण उद्योग मन्त्रालयेन करिष्यते। अपि च अस्य लक्ष्यं भारतस्य समृद्ध भोजन संस्कृतेः विश्वाय परिचयं प्रदातव्यम् अस्ति। आकाशवाण्या सह जाते एकस्मिन् संवादे मन्त्रालयस्य सचिवपदम् अलङ्कुर्वत्या अनिता प्रवीण वर्यया प्रोक्तं यत् 23 राज्यैः सह विभिन्न देशानां न्यूनातिन्यूनं 1200 हितभागिनः स्वकीयोत्पादान् अस्यां प्रदर्शन्यां प्रदर्शयिष्यन्ति। भारतेन 27 अन्यदेशैः यूरोपीय संघेन च सह ब्रिटेन देशे संजाते एकस्मिन् उपवेशने विश्वस्य सर्वप्रथमम् आर्टिफिशियल इंटेलिजेंस सुरक्षा इति सन्धिपत्रं हस्ताक्षरितम्। अस्मिन् सन्धिपत्रे संकल्पः स्वीकृतः अस्ति यत् आर्टिफिशियल इंटेलिजेंस इत्यनेन सम्बद्धानां समस्यानाम् आकलनं परस्परं सम्मिल्य एव करिष्यते। AI सेफ्टी समिट 2023 इति 2 दिवसात्मकम् उपवेशनं ह्यः ब्रिटेनस्य ब्लेचले पार्क इत्यस्मिन् क्षेत्रे समारब्धम्। ब्रिटेन सर्वकारः एकस्मिन् विज्ञप्तौ प्रावोचत् यत् इयं सन्धिः ब्लेचले घोषणा इत्यभिधानेन ज्ञास्यते। ब्रिटेनस्य प्रधानमन्त्री ऋषि सुनक प्रावोचत् यत् इयं घोषणा एका महत्वपूर्णोपलब्धिः अस्ति। विश्वस्य आर्टिफिशियल इंटेलिजेंस इत्यस्मिन् विषये प्रथम वैश्विक सम्मेलनं संबोधयन् केन्द्रीय इलेक्ट्रॉनिक्स सूचना प्रौद्योगिकी राज्यमन्त्री राजीव चन्द्रशेखरः प्रोक्तवान् यत् भारतेन आर्टिफिशियल इंटेलिजेंस इति विषयः स्पष्टता सुरक्षा विश्वासैः दृश्यते। भूटानस्य नरेशः जिग्मे खेसर नामग्याल वांगचुक 8 दिवसानाम् आधिकारिक यात्रायै श्वः भारतम् आगमिष्यति। स्वकीय यात्रावधौ भूटान नरेशः प्रधानमन्त्रिणा नरेन्द्र मोदिना सह अपि वार्तां विधास्यति। सः असम महाराष्ट्रयोः यात्रां विधास्यति। विदेशमन्त्री केन्द्र सर्वकारस्य वरिष्ठाधिकारिणः चापि भूटान नरेशं मिलिष्यन्ति। विदेश मंत्रालयः प्रोक्तवान् यत् अनया यात्रया द्वावेव पक्षौ द्विपक्षीय सहयोगस्य संपूर्ण आयामस्य समीक्षावसरः विभिन्न क्षेत्रेषु अनुकरणीय द्विपक्षीय सहयोग प्रवर्धनावसरा च प्राप्स्यन्ते। तृणमूल कांग्रेस दलस्य संसद सदस्या महुआ मोइत्रा धनम् अधिगृह्य संसदि प्रश्न पृच्छेति प्रकरणे अद्य लोकसभायाः आचार समित्याः समक्षे उपस्थिता संजाता। त्रिभिः केन्द्रीय मन्त्रिभिः प्रदत्ते प्रतिवेदनाधारे संसदि महुआ मोइत्रा इत्यनया परिपृच्छा प्रवर्तते। समित्या एते मन्त्रिणः अस्मिन् प्रकरणे सम्पूर्ण विवरणं प्रदातुम् अध्यर्थिताः आसन्। महुआ मोइत्रा प्रख्यापितानां प्रत्यारोपाणां खण्डनं कृतवती। सहवतया दर्शन हीरानंदानी इत्यनेन सह संसदीय लॉग इन इत्यस्य सूचना प्रदान वृत्तं स्वीकृतम् अस्ति। अवधेयं यत् भाजपा सांसदः निशिकांत दुबे
प्रत्यारोपान् ख्यापितवान् आसीत् यत् तृणमूल कांग्रेस दलस्य महुआ मोइत्रा संसदि प्रश्नपृच्छां कर्तुम् एतस्मात् वणिजः उत्कोचं स्वीकृतवती। एतेषां प्रश्नानाम् उद्देश्यम् अडानी दलं प्रधानमन्त्रिणं नरेन्द्र मोदिनं विरुध्य आक्षेपारोपणम् आसीत्। महुआ मोइत्रा इत्यस्यां प्रश्नपृच्छायै उत्कोच स्वीकरणम् इति प्रकरणम् अधिकृत्य अभियोगख्यापनं कुर्वता सर्वोच्च न्यायालयस्य अधिवक्तृणा जय अनंत देहाद्राई इत्यनेन अपि विगतमासे आचारसमित्या परिपृच्छा कृता आसीत्। संस्कृतवार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज़ ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। नन्दिनी दासः भारतीय मूलस्य लेखिका अस्य वर्षस्य वैश्विक सांस्कृतिक चिन्तनम् इत्यस्मै ब्रिटिश अकादेमी पुस्तक विजेत्री समुद्घोषिता जाता। तस्याः पुस्तकं कोर्टिंग इंडिया इंग्लैंड मुगल भारतम भारतीय साम्राज्यस्य आरम्भः च इत्येतत् मिथ्येतर संबद्ध प्रमुखान्तराष्ट्रीय पुरस्काराय प्रचितमस्ति। ध्यानास्पदं वर्तते यत् इयं लेखिका ऑक्सफोर्ड विश्वविद्यालये आंग्ल साहित्य प्राध्यापिका पदम् अलङ्करोति। वित्तमन्त्री निर्मला सीतारामन् अद्य कोलंबो नगरे भारतीय मूलस्य तमिल नागरिकाणां श्रीलंकायाम् आगमनस्य अवसरे द्विशताब्द स्मृति समारोहे भागं भजिष्यति। सा भारत श्रीलंका व्यापार शिखर सम्मेलनम् अपि संबोधयिष्यति। सम्मेलनस्य विषयः अस्ति संपर्क वृद्धि समृद्धिभ्यः परस्पर सहयोगम्। अस्य उद्देश्यं द्वयोः एव देशयोः मध्ये आर्थिक सहयोगस्य व्यापारस्य च वर्धनम् अस्ति। वित्तमन्त्री भारत श्रीलंका राजनयिक सम्बन्धानां रणनीतिक महत्त्वं समधिकं सुदृढं कर्तुं श्रीलंकायाः राष्ट्रपतिना प्रधानमन्त्रिणा च सह अपि वैचारिक विमर्शं करिष्यति। श्रीलंकायां धार्मिक स्थलानां सौरविद्युतीकरणाय सन्धिज्ञापने हस्ताक्षरं भविष्यति। इयं परियोजना भारतस्य 40,00,000 कोटि रूप्यकाणां सहयोगेन समारप्स्यते। सा जाफना त्रिंकोमाली क्षेत्रयोः भारतीय स्टेट बैंक इत्यस्य द्वयोः नूतन शाखयोः अपि उद्घाटनं करिष्यति। महिलानां सुदीर्घ कूर्दन प्रतियोगितायां केरलस्य आंसी सोजनः स्वर्णपदकं विजितवती। अपि च महिलानां जैवलिन प्रक्षेपण इति क्रीडायां हरियाणायाः शिल्पा रानी स्वर्णपदकं विजितवती। 50 मीटर मितस्य फ्री स्टाइल इति तरणस्पर्धायां विरधावाल खरे स्वकीयमेव कीर्तिमानं संत्रोट्य नूतन कीर्तिमानं संस्थापितवती। डेक्थलॉन स्पर्धायां नवदिल्ल्याः तेजस्विन शंकरः स्वर्णपदकं प्राप्तवती। अपरत्र तमिलनाडु राज्यस्य पुरुषदलम् आन्ध्रप्रदेशस्य महिलादलं च 400 मीटर मितस्य रिले इति धावन प्रतियोगितायां विजयम् अध्यगच्छताम्। महाराष्ट्रेण 56 स्वर्णपदकैः सह 42,100 पदकानि विजित्य पदकतालिकायां स्वकीय वर्चस्वं यथावत् धृतमस्ति। आईसीसी इति क्रिकेट विश्व चषक क्रीडा द्वन्द्वे मुम्बय्याः वानखेड़े स्टेडियम इति क्रीडाङ्गणे भारतं श्रीलंकां सम्मुखी करोति। अधुनापि इयं स्पर्धा प्रचलति। श्रीलंका दलं टॉस इति पणकं विजित्य कन्दुकक्षेपणस्य निर्णयं स्वीकृतवत्। अस्मिन् विश्वचषक द्वन्द्वे द्वे एव दले अधुना यावत् क्रमशः 6 क्रीडा स्पर्धासु अक्रीडताम्। श्रीलंका दलेन 4 क्रीडा स्पर्धासु पराजयः अधिगतः, येन श्रीलंका दलं प्रतियोगितायाः बहिर्गन्तुं शक्नोति। अपरत्र अद्य क्रीडायां विजयानन्तरं भारतस्य उपान्त्यचक्रे प्रवेशं सुनिश्चितं भविष्यति। इति वार्ताः।